देव्यै नमः। ब्रह्मलीन श्री स्वामी ओंकारानंदाय नमः। Today let us learn Bhagavad Gita chapter 14 Gunatraya Vibhaga Yoga shloka numbers 21 to 25. Repeat after me. अर्जुन उवाच अर्जुन उवाच कैर्लिङ्गैत्रीन् गुणानेतान् कैर्लिङ्गैत्रीन् गुणानेतान् कैर्लिङ्गैत्रीन् गुणानेतान् अतीतो भवति प्रभो अतीतो भवति प्रभो अतीतो भवति प्रभो किमाचार कथं चैतान् किमाचार कथं चैतान् किमाचार कथं चैतान् त्रीन् गुणानतिवर्तते त्रीन् गुणानतिवर्तते त्रीन् गुणानतिवर्तते. Let us chant together. कैर्लिङ्गैत्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचार कथं चैतान् त्रीन् गुणानतिवर्तते. Now you chant. कैर्लिङ्गैत्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचार कथं चैतान् त्रीन् गुणानतिवर्तते. Well done. Listen to me. कैर्लिङ्गैत्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचार कथं चैतान् त्रीन् गुणानतिवर्तते. Repeat after me. Shloka number 22. Shri Bhagavanuvach. श्री भगवानुवाच प्रकाशं च प्रवृत्तिं च प्रकाशं च प्रवृत्तिं च प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव मोहमेव च पाण्डव मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न द्वेष्टि सम्प्रवृत्तानि न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति न निवृत्तानि काङ्क्षति न निवृत्तानि काङ्क्षति. Let us chant together. प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति. Now you chant. प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति. Listen to me. प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति. Repeat after me. Shloka number 23. उदासीनवदासीनो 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 गुणैर्यो न विचाल्यते गुणैर्यो न विचाल्यते गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव गुणावर्तन्त इत्येव गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते योऽवतिष्ठति नेङ्गते योऽवतिष्ठति नेङ्गते. Let us chant together. उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते. Now you chant. उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते. Listen to me.
उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते. Repeat after me. Shloka number 24. Samadukkhasukkhasvastah समदुःखसुखस्वस्थः समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः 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 तुल्यप्रिया प्रियो धीरः तुल्यप्रिया प्रियो धीरः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः तुल्यनिन्दात्मसंस्तुतिः तुल्यनिन्दात्मसंस्तुतिः. Let us chant together shloka number 24, a very beautiful shloka. समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः. Now you chant. समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः. Listen to me. समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः. Repeat after me. Shloka number 25, last shloka of the day. मानापमानयोस्तुल्यः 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 तुल्यो मित्रारिपक्षयो तुल्यो मित्रारिपक्षयो तुल्यो मित्रारिपक्षयो सर्वारम्भपरित्यागी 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 गुणातीत स उच्यते गुणातीत स उच्यते गुणातीत स उच्यते. Let us chant together. मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयो सर्वारम्भपरित्यागी गुणातीत स उच्यते. Now you chant. मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयो सर्वारम्भपरित्यागी गुणातीत स उच्यते. Listen to me. मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयो सर्वारम्भपरित्यागी गुणातीत स उच्यते. Now listen to all the shlokas of the day. Arjuna uvacha कैर्लिङ्गै त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचार कथं चैतान् त्रीन् गुणानतिवर्तते. श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति. उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते. समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः. मानापमानयोस्तुल्यः
तुल्यो मित्रारिपक्षयो सर्वारंभ परित्यागी गुणातीत स उच्यते. Arjuna asks Lord Krishna, what are the marks of him who has risen above these three gunas? What is his way of life? And how does he pass beyond the three gunas? Lord Krishna said, O Arjuna, he who hates not enlightenment, which is born of sattva, and activity, which is born of rajas, and even delusion, which is born of tamas when prevalent, nor desire them when they arise. He who sits like one unconcerned by the gunas, like a witness, is not disturbed by the gunas, knowing that the gunas alone move among the gunas, sits without being shaken, established in the identity with God, regards pleasure and pain alike, relies on himself, views a clod of earth, a stone, and a piece of gold as equal in value, dear and not dear are equal, firm in mind, and views censure and praise alike. He who is equipoised in honor and dishonor is alike to friend and foe, and has abandoned the sense of doership in all undertakings, is said to have risen above the three gunas. अर्जुन बोले, हे प्रभो, इन तीनों गुणों से अतीत हुआ मनुष्य किन लक्षणों से युक्त होता है? उसके आचरण कैसे होते हैं? और इन तीनों गुणों का अतिक्रमण कैसे किया जा सकता है? श्री भगवान बोले, हे पांडव, प्रकाश और प्रवृत्ति तथा मोह ये सभी अच्छी तरह से प्रवृत्त हो जाए तो भी गुणातीत मनुष्य इनसे द्वेष नहीं करता, और ये सभी निवृत्त हो जाए तो इनकी इच्छा नहीं करता. जो उदासीन की तरह स्थित है और जो गुणों के द्वारा विचलित नहीं किया जा सकता तथा गुणी ही गुणों में बरत रहे हैं, इस भाव से जो अपने स्वरूप में ही स्थित रहता है और स्वयं कोई भी चेष्टा नहीं करता. जो धीर मनुष्य दुख सुख में सम तथा अपने स्वरूप में स्थित रहता है, जो मिट्टी के ढेले, पत्थर और सोने में सम रहता है, जो प्रिय अप्रिय में सम रहता है, जो अपनी निंदा स्तुति में सम रहता है, जो मान अपमान में सम रहता है, जो मित्र शत्रु के पक्ष में सम रहता है, और जो संपूर्ण कर्मों के आरंभ का त्यागी है, वह मनुष्य गुणातीत कहा जाता है.